श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे 31 सर्गः। सकामिनं दीनमदीनसत्त्वं शोकाभिपन्नं समुदीर्णकोपं नरेन्द्रसूनुर्नरदेवपुत्रं रामानुजः पूर्वजमित्युवाच। न वानरः स्थास्यति साधुवृत्ते न मन्यते कर्मफलानुषङ्गान् न भोक्ष्यते वानरराज्यलक्ष्मीं तथा हि नाभिक्रमतेऽस्य बुद्धिः। मतिक्षयाद्ग्राम्यसुखेषु सक्तः तव प्रसादाप्रतिकारबुद्धिः हतोऽग्रजं पश्यतु वीरवालिनम् न राज्यमेवं विगुणस्य देयम्। न धारये कोपमुदीर्णवेगं निहन्मि सुग्रीवमसत्यमद्य हरिप्रवीरैः सह वालिपुत्रः नरेन्द्रपुत्र्या विचयं करोतु। तमात्तबाणासनमुत्पतन्तम् निवेदितार्थं रणचण्डकोपम् उवाच रामः परवीरहन्ता स्ववेक्षितं सानुनयं च वाक्यम्। न हि वै त्वद्विधो लोके पापमेवं समाचरेत् कोपमार्येण यो हन्ति स वीरः पुरुषोत्तमः। नेदमत्र त्वया ग्राह्यं साधुवृत्तेन लक्ष्मण तां प्रीतिमनुवर्तस्व पूर्ववृत्तं च सङ्गतम्। सामोपहितया वाचा रूक्षाणि परिवर्जयन् वक्तुमर्हसि सुग्रीवं व्यतीतं कालपर्यये। सोऽग्रजेनानुशिष्टार्थः यथावत्पुरुषर्षभः प्रविवेश पुरीं वीरः लक्ष्मणः परवीरः। ततः शुभमतिः प्राज्ञः भ्रातुः प्रियहिते रतः लक्ष्मणः प्रतिसंरब्धः जगाम भवनं कपेः। शक्रबाणासनप्रख्यं धनुः कालान्तकोपमः प्रगृह्य गिरिशृङ्गाभं मन्दरः सानुमानिव। यथोक्तकारी वचनं उत्तरं चैव सोत्तरम् बृहस्पतिसमो बुद्ध्या मत्वा रामानुजस्तदा कामक्रोधसमुत्थेन भ्रातुः क्रोधाग्निनावृतः प्रभञ्जन इवाप्रीतः प्रययौ लक्ष्मणस्ततः। सालतालाश्वकर्णांश्च तरसा पातयन् बलात्
पर्यस्यन् गिरिकूटानि द्रुमानन्यांश्च वेगितः शिलाश्च शकलीकुर्वन् पद्भ्यां गज इवाशुगः दूरामेकपदीं त्यक्त्वा ययौ कार्यवशाद्रुतम् तामपश्यद्बलाकीर्णां हरिराजमहापुरीं दुर्गामिक्ष्वाकुशार्दूलः किष्किन्धां गिरिसङ्कटे रोषात् प्रस्फुरमाणोष्ठः सुग्रीवं प्रति लक्ष्मणः ददर्श वानरान् भीमान् किष्किन्धाया बहिश्चरान् तं दृष्ट्वा वानराः सर्वे लक्ष्मणं पुरुषर्षभं शैलशृङ्गाणि शतशः प्रवृद्धांश्च महीरुहान् जगृहुः कुञ्जरप्रख्याः वानराः पर्वतान्तरे तान् गृहीतप्रहरणान् सर्वान् दृष्ट्वा तु लक्ष्मणः बभूव द्विगुणं क्रुद्धः बहुविन्धनैवानलः तं ते भयपरीताङ्गाः क्षुब्धं दृष्ट्वा प्लवङ्गमाः कालमृत्युयुगान्ताभं शतशो विद्रुता दिशः ततः सुग्रीवभवनं प्रविश्य हरिपुङ्गवाः क्रोधमागमनं चैव लक्ष्मणस्य न्यवेदयन् तारया सहितः कामी सक्तः कपिवृषोरहः न तेषां कपिसिंहानां शुश्राववचनं तदा ततः सचिवसन्दिष्टाः हरयो रोमहर्षणाः गिरिकुञ्जरमेघाभाः नगरान्निर्ययुस्तदा नखदंष्ट्रायुधाः सर्वे वीरा विकृतदर्शनाः सर्वे शार्दूलदंष्ट्राश्च सर्वे च विकृताननाः दशनागबलाः केचित् केचिद्दशगुणोत्तराः केचिन्नागसहस्रस्य बभूवुः तुल्यवर्चसः ततस्तैः कपिभिर्व्याप्तां द्रुमहस्तैर्महाबलैः अपश्यल्लक्ष्मणः क्रुद्धः किष्किन्धां तां दुरासदाम् ततस्ते हरयः सर्वे प्राकारपरिखान्तरात् निष्क्रम्योदग्रसत्वास्तु तस्थुः आविष्कृतं तदा सुग्रीवस्य प्रमादञ्च पूर्वजस्यार्थमात्मवान् दृष्ट्वा क्रोधवशं वीरः पुनरेव जगामसः स दीर्घोष्णमहोच्छ्वासः कोपसंरक्तलोचनः बभूव नरशार्दूलः स धूम इव पावकः
बाणशल्यस्फुरज्जिह्वः सायकासनभोगवान् स्वतेजो विषसङ्घातः पञ्चास्यैव पन्नगः तं दीप्तमिव कालाग्निं नागेन्द्रमिव कोपितं समासाद्याङ्गदस्त्रासात् विषादमगमत्परम् सोऽङ्गदं रोषतां राक्षः सन्दिदेशमहायशाः सुग्रीवः कथ्यतां वत्स ममागमनमित्युत एष रामानुजः प्राप्तः त्वत्सकाशमरिन्दमा भ्रातुर्व्यसनसन्तप्तः द्वारि तिष्ठति लक्ष्मणः तस्य वाक्यं यदि रुचिः क्रियतां साधु वानरा इत्युक्त्वा शीघ्रमागच्छ वत्स वाक्यमरिन्दमा लक्ष्मणस्य वचः श्रुत्वा शोकाविष्टोऽङ्गदोऽब्रवीत् पितुः समीपमागम्य सौमित्रिरयमागतः अथाङ्गदस्तस्य सुतीव्रवाचा सम्भ्रान्तभावः परदीनवक्त्रः निर्गत्य पूर्वं नृपतेस्तरस्वी ततो रुमायाश्चरणौ ववन्दे सङ्गृह्य पादौ पितुरुग्रतेजाः जग्राहमातुः पुनरेव पादौ रुमायाश्च निपीडयित्वा निवेदयामास ततस्तदर्थम् स निद्रामदसंवीतः वानरो न विबुद्धवान् बभूव मदमत्तश्च मदनेन च मोहितः ततः किलकिलां चक्रुः लक्ष्मणं प्रेक्ष्य वानराः प्रसादयन्तस्तं क्रुद्धं भयमोहितचेतसः ते महौघनिभं दृष्ट्वा वज्राशनिसमस्वनं सिंहनादं समं चक्रुः लक्ष्मणस्य समीपतः तेन शब्देन महता प्रत्यबुध्यत वानरः मदविह्वलतां राक्षः व्याकुलस्रग्विभूषणः अधाङ्गदवचः श्रुत्वा तेनैव च समागतौ मन्त्रिणौ वानरेन्द्रस्य सम्मतोदारदर्शनौ प्लक्षश्चैव प्रभावश्च मन्त्रिणावर्थधर्मयोः वक्तुमुच्चावचं प्राप्तं लक्ष्मणं तौ शशंसतुः प्रसादयित्वा सुग्रीवं वचनैः सार्थनिश्चितैः आसीनं पर्युपासीनौ यथा शक्रं मरुत्पतिम् सत्यसन्धौ महाभागौ भ्रातरौ रामलक्ष्मणौ वयस्य भावं सम्प्राप्तौ राज्यार्हौ राज्यदायिनौ तयोरेको धनुष्पाणिः
द्वारि तिष्ठति लक्ष्मणः यस्य भीताः प्रवेपन्तः नादान् मुञ्चन्ति वानराः स एष राघवभ्राता लक्ष्मणो वाक्यसारथिः व्यवसायरथः प्राप्तः तस्य रामस्य शासनात् अयं च तनयो राजन् तारायादयितोऽङ्गदः लक्ष्मणेन सकाशं ते प्रेषितस्त्वरया नघ सोऽयं रोषपरीताक्षः द्वारि तिष्ठति वीर्यवान् वानरान् वानरपते चक्षुषा निर्दहन्निव तस्य मूर्ध्ना प्रणम्य त्वं सपुत्रः सह बान्धवः गच्छ शीघ्रं महाराज रोषो ह्यद्य निवर्त्यताम् यदाह रामो धर्मात्मा तत्कुरुष्व समाहितः राजन् तिष्ठ स्वसमये भव सत्यप्रतिश्रवः इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 31 सर्गः।